जै जयजैवासवी ॐ वासवी, यदक्षरपदभ्रष्टं मात्रानं च यद्भवे तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते भगवत्समर्पणं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्य सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि काले वर्षतु पर्जन्यः पृथिवीं सस्यशालिनीम् देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोका समस्तास्सुखिनो भवन्तु लोका समस्तास्सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः